नमः शिवाय। श्री शिवमहापुराणम् कैलाससंहितायाम् अथ सप्तदशोऽध्यायः। शिवाद्वैतज्ञानयादिसृष्टिकथनञ्च। वामदेव उवाच नियत्यधस्तात् प्रकृतेरुपरि स्थापुमानिति पूर्वत्र भवता प्रोक्तमिदानीं कथमन्यथा मायया संकुचद्रूपस्तदाधास्तादिति प्रभो इति मे संशयं नाथ छेत्तुमर्हसि तत्त्वतः। श्रीसुब्रह्मण्य उवाच अद्वैतशैववादोऽयं द्वैतं न सहते क्वचित् द्वैतं च नश्वरं ब्रह्माद्वैतं परमनश्वरं सर्वज्ञः सर्वकर्ता च शिवा सर्वेश्वरो गुणः त्रिदेवजनको ब्रह्म सच्चिदानन्दविग्रहः स एव शङ्करो देवा स्वेच्छया च सुमायया संकुचद्रूप इव सन्पुरुषा सम्बभूवः कलादिपञ्चकेनैव भोक्तृत्वेन प्रकल्पितः प्रकृतिस्थापुमानेश भुक्ते प्रकृतिजान् गुणान् इति स्थानाद्वयान्तस्थः पुरुषो न विरोधकः संकुचन्निजरूपाणां ज्ञानादीनां समष्टिमान् सत्त्वादिगुणसार्ध्यं च बुद्ध्यादितृतीयात्मकं चित्तं प्रकृतितत्त्वं तदासीत् सत्त्वादिकारणात् सात्विकादिविभेदेन गुणप्रकृतिसम्भवा गुणेभ्यो बुद्धिरुत्पन्ना वस्तुनिश्चयकारिणी ततो महान् अहङ्कारस्ततो बुद्धीन्द्रियाणि च जातानि मनसो रूपं च संकल्पविकल्पकं बुद्धीन्द्रियाणि श्रोत्रत्वात् चक्षुर्जिह्वा च नासिका शब्दस्पर्शश्च रूपं च रसो गन्धश्च गोचरः बुद्धीन्द्रियाणा कथिता श्रोत्रादिक्रमतस्ततः वैकारिकाद अहङ्कारात् तन्मात्राण्यभवन् क्रमात् तानि प्रोक्तानि सूक्ष्माणि मुनिभिस्तत्त्वदर्शिभिः कर्मेन्द्रियाणि ज्ञेयानि स्वकार्यसहितानि च विप्रर्षे वाक्करौ पादौ पायोपस्थौ च तत्क्रिया वचनादानगमन विसर्गानन्दसंहिता भूतादिकादहङ्कारात् तन्मात्राण्यभवन् क्रमात् तानि सूक्ष्माणि रूपाणि शब्दादूनामिति स्थितिः तेभ्यश्चाकाशवायुवग्निजलभूमिजने क्रमात् विज्ञेया मुनिशार्दूल पञ्चभूतमितिष्यते अवकाशप्रदानं च वाहकत्वं च पावनं संरम्भोदाहरणं तेषां व्यापारा परिकीर्तिता। वामदेव उवाच भूतसृष्टिपुरा प्रोक्ता कलादिभ्यः कथं पुनः अन्यथा प्रोच्यते स्कन्धः सन्देहोऽत्र महान् मम आत्मतत्त्वमकारा स्याद्विद्या स्यादुस्ततः परं शिवतत्त्वं मकारा स्याद्वामदेवेति चिन्त्यतां बिन्दुनादौ तु विज्ञेयौ सर्वतत्त्वार्थकाबुभौ तत्रत्या देवतायाश्च तामुने शृणु साम्प्रतं ब्रह्मा विष्णुश्च रुद्रश्च महेश्वर सदाशिवौ ते साक्षात् शिवस्यैव मूर्तया श्रुतिभिश्रुता इत्युक्तं भवता पूर्वमिदानीम् उच्यतेऽन्यथा तन्मात्रेभ्यो भवन्तीति सन्देहोऽत्र महान् मम कृत्वा तत्करुणां स्कन्द संशयं छेत्तुमर्हसि इत्याकर्ण्यमुनेर्वाक्यं कुमारा प्रत्यभाषत। श्रीसुब्रह्मण्य उवाच तस्माद्वेति समारभ्य भूतसृष्टिक्रमे मुने तान् शृणस्व महाप्राज्ञ सावधानतयादरात्
जातानि पंचभूतानि कलाभ्य इति निश्चितं स्थूलप्रपञ्चरूपाणि तानि भूतपतिर्वपुः शिवतत्त्वादिपृथिव्यन्तं तत्त्वानाम् उदयक्रमे तन्मात्रेभ्यो भवन्तीति वक्तव्यानि क्रमान्मुने तन्मात्राणां कलानाम् अप्यैक्यं स्याद्भूतकारणम् अविरुद्धत्वमेवात्र विद्धि ब्रह्मविदाम्बर स्थूलसूक्ष्मात्मके विश्वे चन्द्रसूर्यादयो गृहा सनक्षत्राश्च सञ्जातास्तथान्ये ज्योतिषां गणा ब्रह्मविष्णुमहेशादिदेवता भूतजातयः इन्द्रादयोऽपि दिक्पाला देवाश्च पितरोऽसुरा राक्षसा मानुषाश्चान्ये जङ्गमत्तविभागिनः पशवा पक्षिणा कीटा पन्नगादिप्रभेदिनः तरुगुल्मलतौषध्या पर्वताश्चाष्टविस्तृता गङ्गाद्या सरिता सप्त सागराश्च महर्धयः यत्किञ्चिद्वस्तु जातं तत्सर्वमत्र प्रतिष्ठितं विचारणीयं सद्बुद्ध्या न बहिर्मुनिसत्तम स्त्रीपुं रूपमिदं विश्वं शिवशक्त्यात्मकं बुधै भवादृशैरुपास्यं साक्षिवज्ञानविशारदै सर्वं ब्रह्मेत्युपासीत सर्वं वै रुद्र इत्यपि श्रुतिराह मुने तस्मात् प्रपञ्चात्मा सदाशिवः अष्टत्रिंशत् कलान्यास सामर्थ्याद्वैतभावना सदाशिवोऽहमेवेति भवितात्मा गुरुशिवः एवं विचारे सच्छिष्यो गुरुस्यात् स शिवा स्वयं प्रपञ्चदेवता यन्त्रमन्त्रात्मा न हि संशयः आचार्यरूपया विप्र सञ्छिन्नाखिलबन्धनः शिशु शिवपदासक्तो गुरुवात्मा भवति ध्रुवम् यदस्ति वस्तु तत्सर्वं गुरुप्राधान्ययोगतः समस्तं व्यस्तमपि च प्रणवार्थप्रचक्षते रागादिदोषरहितं वेदसाराशिबोधिसः तुभ्यं मे कथितं प्रीत्याद्वैतज्ञानं शिवप्रियम् यो ह्यन्यथैतन्मनुते मद्वचो मदगर्वितः देवो वा मानवा सिद्धो गन्धर्वो मनुजोऽपि वा दुरात्मनस्तस्य शिरा छिन्द्यां समतया ध्रुवं सक्षक्त्या रिपुकालाग्निकल्पया न हि संशयः भवानेव मुने साक्षात् शिवाद्वैतविदाम्बरः शिवज्ञानोपदेशे हि शिवाचारप्रदर्शकः यद्देयभस्मसम्पर्का सङ्क्षिन्ना जगव्रजो शुचिः महापिशाचः सम्प्राप्य त्वत्कृपातः सतां गतिं शिवयोगीति सङ्ख्यातस्त्रिलोकविभवो भवान् भवत्कटाक्षसम्पर्कात् पशुपतिर्भवेत् तव तस्य मयिपेक्षा लोकशिक्षार्थमादरात् लोकोपकारकरणे विचरन्ति ह्य साधवः इदं रहस्यं परमं प्रतिष्ठितमतस्त्वयि त्वमपि श्रद्धया भक्त्या प्रणवेष्वेव सादरम् उपविश्य च तान् सर्वान् संयोज्य परमेश्वरी शिवाचारं ग्राहयस्व भूतिरुद्राक्षमिश्रितम् त्वं शिवो हि शिवाचारी सम्प्राप्ताद्वैतभावतः विचरन् लोकरक्षायै सुखमक्षयमाप्नुहि सूत उवाच श्रुत्वेदमद्भुतमतं हि षडाननोक्तं वेदान्तनिष्ठितमृषिस्तु विनम्रमूर्तिः भूत्वा प्रणम्य बहुशो भुवि दण्डवत् तत्पादारविन्दविहरन्मधुपत्वमाप। इति श्री शिव महापुराणे षष्ठ्यां कैलाससंहितायां शिवाद्वैतज्ञानकथनादि सृष्टिवर्णनं नाम सप्तदशोऽध्यायः। अथाष्टादशोऽध्यायः।
शिष्यकरणविधिः। शौनक उवाच श्रुत्वा वेदान्तसारं तद्रहस्यं परमाद्भुतं किं पृष्टवान् वामदेवो महेश्वरसुतं तदा। धन्यो योगी वामदेवा शिवज्ञानरता सदा यत्सम्बन्धात् कथोत्पन्ना दिव्या परमपावनी इति श्रुत्वा मुनीनां तद्वचनं प्रेमगर्भितं। सूता प्राह प्रसन्नस्ताञ्छिवासक्तमना बुधा। सूत उवाच धन्या यूयं महादेव भक्ता लोकोपकारका शृणुध्वं मुनया सर्वे संवादं च तयो पुनः। श्रुत्वा महेशतनय वचनं द्वैतनाशकम् अद्वैतज्ञानजनकं सन्तुष्टो भून्महामुनिः। नत्वा स्तुत्वा च विविधं कार्तिकेयं शिवात्मजं पुनः पप्रच्छ तत्त्वं हि विनयेन महामुनिः। वामदेव उवाच भगवन् सर्वतत्त्वज्ञ षण्मुखामृतवारिधे गुरुत्वं कथमेतेषां यतीनां भावितात्मनां जीवानां भोगमोक्षादि सिद्धि सिद्ध्यति यद्वशात् पारंपर्य विना नैषामुपदेशाधिकारिता। एवं च क्षौरकर्मार्गं स्नानं च कथमीदृशम् इति विज्ञापय स्वामिन् संशयं छेत्तुमर्हसि। इति श्रुत्वा कार्तिकेयो वामदेववचा स्मरन् शिवं शिवां च मनसाभ्याचष्टुमुपचक्रमे। श्रीसुब्रह्मण्य उवाच योगपट्टं प्रवक्ष्यामि गुरुत्वं येन जायते तव स्नेहाद्वामदेव महद्गोप्यं विमुक्तिदं। वैशाखे श्रावणे मासि तथा स्वयुजि कार्तिके मार्गशीर्षे च माघे वा शुक्लपक्षे शुभे दिने पंचम्यां पौर्णमास्यां वा कृतप्राभातिकक्रियः। लब्धानुज्ञस्तु गुरुणा स्नात्वा नियतमानसः परियक्शौचं कृत्वा तद्वाससाङ्गं प्रमृज्य च द्विगुणं दूरमावाद्य वाससी परिधाय च क्षालिताङ्घ्रिर्दुराचम्य भस्मसद्यादिमन्त्रतः धारयेद्दिशमादाय समुद्धूलनमार्गतः। गृहीतहस्तो गुरुणा सानुकूलेन वै मुने सशिष्या साञ्जलि स्वाभ्यां हस्ताभ्यां प्राङ्मुखो यथा तथोपवेष्टितस्तिष्ठेन्मण्डपे समलङ्कृते गुरुवासनवरे शुद्धे चैलाजिनकुशोत्तरे। अथ देशिक आदाय शङ्खं साधारमस्त्रतः विशोध्य तस्य पुरतः स्थापयेत् सानुकूलतः। साधारं शङ्खमपि च सम्पूज्य कुसुमादिभिः निक्षिपेदस्त्रवर्मभ्यां शोधितं तत्र सज्जलम् आपूर्य पूर्ववत्पूज्ये षडङ्गोक्तक्रमेण च प्रणवेन पुनस्तद्वै सप्तधैवाभिमन्त्रयेत्। अभ्यर्च्य गन्धपुष्पाद्यैर्धूपदीपौ प्रदर्श्य च संरक्षास्त्रेण तं शङ्खं वर्मणाथावगुण्ठयेत्। धेनुशङ्खाख्यमुद्रे च दर्शयेदत देशिकः पुनः स पुरतः शङ्ख दक्षिणे देश उत्तमे। पूजार्भ्युक्तिविधानेन सुन्दरं मण्डलं शुभं कुर्यात् सम्पूजयेत्तं च सुगन्धकुसुमादिभिः। साधारं शोधितं शुद्धं घटं तन्तोपरिष्कृतं धूपितं स्थापितं शुद्धवासितोत्प्रपूरितं पञ्चपत्रैश्च मृत्तिकाभिश्च पञ्चभिः मिलितं च सुगन्धेन लेपयेत्तं मुनीश्वर। वस्त्राम्रदलदुर्वाग्र नारिकेलसुमैस्ततः तं घटं वस्तुभिश्चान्यैः संस्कुर्यात् समलङ्कृतं। विन्यसेत् पञ्चरत्नानि घटे तत्र मुनीश्वर। हिरण्यं चापि तेषां वा भावे भक्त्या प्रविन्यसेत्। नीलाख्यरत्नं च तथा रत्ने माणिक्यहेमनि
प्रवालगोमेदके च पञ्चरत्नमिदं स्मृतं नृम्लस्कमिति सम्प्रोक्ष्य ग्लूमित्यन्तेऽथ देशिकः सम्यग्विधानता प्रीत्या सानुकूला समर्चयेत् आधारशक्तिमारभ्य यजनोक्तविधानतः पञ्चावरणमार्गेण देवमावाह्य पूजयेत् निवेद्यपायसानञ्च ताम्बूलादि यथा पुरा नामाष्टकार्चनान्तं च कृत्वा तमभिमन्त्रयेत् प्रणवाष्टोत्तरशतं ब्रह्मभिः पञ्चभिक्रमात् सद्यादिशान्तमप्यस्त्रं रक्षितं वर्मणा पुनः अवगुण्ठ्य प्रदर्श्याथ धूपदीपौ च भक्तितः धेनुयोन्याख्यमुद्रे च सम्यक् तत्र प्रदर्शयेत् ततश्च देशिकस्तस्य दर्भैराच्छाद्य भक्ततः मण्डलस्थे सद्दिग्भागे चतुरस्रं प्रकल्पयेत् तदुपर्यासनं रम्यं कल्पयित्वा विधानतः तत्र संस्थापयेत् क्षिप्यं तं शिशुं सानुकूलतः तथा कुम्भं समुत्थाप्य स्वस्तिवाचनपूर्वकम् अविषिञ्चेत् गुरुशिष्यं प्रादक्षिण्येन मस्तके प्रणवं पूर्वमुच्चार्य सप्तधा ब्रह्मभिस्ततः पञ्चभिश्चाभिषेकान्ते शङ्खोदेनाभिवेष्टयेत् चारुदीपं प्रदर्श्यात् वाससा परिमृज्य च नूतनं दोरकौपीनं वाससे परिधापयेत् क्षालिताङ्घ्रिर्दुराचम्य धृतभस्म गुरुशिशुं हस्ताभ्यामवलम्ब्यात हस्तौ मण्डपमध्यतः तदङ्गेषु समालिप्य तद्भस्म विधिना गुरुः आसने सम्प्रविश्यात कल्पिते स्थापयेत् सुखम् पूर्वाभिमुखमात्मीय तत्त्वज्ञानाभिलाषिणं श्वासनस्थो गुरुर्ब्रूयाद् अमलात्मा भवेति तं गुरुश्च परिपूर्णोऽस्मि शिव इत्यचलस्थितिः समाधिमाचरेत् सम्यक् मुहूर्तं गूढमानसः पश्चात् उन्मील्य नयने सानुकूलेन चेतसा साञ्जलिं संस्थितं शुद्धं पश्येच्छिष्य मनाकुलः स्वहस्तं भसितालिप्तं भिन्नस्य शिशुमस्तके दक्षश्रुतावुपदिशेत् हंसासोऽहमिति स्फुटं तत्राद्याहं पदस्यार्थासक्त्यात्मा स शिवा स्वयं स एवाहं शिवोऽस्मीति स्वात्मानं संविभावयः य इत्यणोरर्थतत्त्वमुपदिश्य ततो वदेत् अवान्तराणां वाक्यानाम् अर्थतात्पर्यमादरात् वाक्यानि वच्मि ते ब्रह्मन् सावधानमते शृणु तानि धारय चित्ते स ब्रूयादिति संस्फुटम् इति श्रीशिवमहापुराणे षष्ठ्यां कैलाससंहितां संन्यासपद्धतौ शिष्यकरणविधिर्नामाष्टादशोऽध्यायः। अथैकोनविंशोऽध्यायः। योगपट्टविधिः। सुब्रह्मण्य उवाच अथ महावाक्यानि प्रज्ञानं ब्रह्म अहं ब्रह्मास्मि तत्त्वमसि अयमात्मा ब्रह्म ईशावास्यमिदं सर्वं प्राणोऽस्मि प्रज्ञानात्मा यदेवेह तदमुत्र यदमुत्र तदन्विह अन्यदेव तद्विदितादत्थो अविदितादपि ईशत आत्मान्तर्याम्यमृतः
स यश्चायं पुरुषो यश्चासावादित्ये स एकः अहमस्मि परं ब्रह्म परं परपरात् परं वेदशास्त्रगुरुत्वात्तु स्वयमानन्दलक्षणं सर्वभूतस्थितं ब्रह्म तदेवाहं न संशयः तत्त्वस्य प्राणोऽहमस्मि पृथिव्याः प्राणोऽहमस्मि अपां च प्राणोऽहमस्मि तेजसश्च प्राणोऽहमस्मि वायोश्च प्राणोऽहमस्मि आकाशस्य प्राणोऽहमस्मि त्रिगुणस्य प्राणोऽहमस्मि सर्वोऽहं सर्वात्मकोऽहं संसारी यद्भूतं यच्च भव्यं यद्वर्तमानं सर्वात्मकत्वात् अद्वितीयोऽहं सर्वं खल्विदं ब्रह्म सर्वोऽहं विमुक्तोऽहं योऽसौ सोऽहं हंसः सोऽहमस्मि इत्येवं सर्वत्र सदा ध्यायेदिति। अथ महावाक्यानाम् अर्थमाह। प्रज्ञानं ब्रह्मवाक्यार्थः पूर्वमेव प्रबोधितः। अहं पदस्यार्थभूता सत्यात्मा परमेश्वरः। अकारा सर्ववर्णाग्रा प्रकाशा परमा शिवा। अकारो व्योमरूपा साक्षात्व्यात्मा सम्प्रकीर्तितः। शिवशक्त्योस्तु संयोगात् आनन्दा सततोदितः। ब्रह्मेति शिवशक्त्योस्तु सर्वात्मत्वमिति स्फुटं। पूर्वमेवोपदिष्टं तत्सोऽहमस्मीति भावयेत्। तत्त्वमित्यत्र तदिति तच्छब्दार्थः प्रबोधितः। अन्यथा सोऽहमित्यत्र विपरीतार्थभावना। अहं शब्दस्तु पुरुषस्तदिति स्यान्नपुंसकम्। एवमन्योन्यवैरुध्यादन्वयो न भवेत्तवेत्। स्त्रीपुंरूपस्य जगता कारणं चान्यथा भवेत्। सतत्त्वमसीत्येव मृपदेशार्थभावना। अयमात्मेति वाक्ये च पुंरूपं पदयुग्मकम्। ईशेन रक्षणीयत्वात् ईशावास्यमिदं जगत्। प्रज्ञानात्मा यदेवेह तदमुत्रेति चिन्तयेत्। यास एवेति विद्वद्भिः सिद्धान्तेभिरुच्यते। उपरिस्थितवाक्ये च यो मुत्र स इह स्थितः इति पूर्ववदेवार्थः पुरुषो विदुषां मतः। अन्यदेव तद्विदितादतो अविदितादपि। अस्मिन् वाक्ये फलस्यापि वैपरीत्यविभावना। यथा स्यात् तद्देवात्र वक्ष्यामि श्रूयतां मुने। अयथा विदिताक्षब्दो पूर्ववद्विदितादिति। प्रवृत्त्या स्यात् तद्विदितात् तथैवाविदितात् परम्। अन्यदेव हि संसिद्ध्यै न भवेदिति निश्चितम्। एष त आत्मान्तर्यामी यो मृतश्च शिवा स्वयं। यश्चायं पुरुषे शम्भुर्यश्चादित्ये व्यवस्थितः। स चासौ सेति पार्थक्यं नैकं सर्वं स ईरितः। सोपाधिद्वयमस्यार्थ उपचारात् तथोच्यते। तशम्भुना तं श्रुतयो वदन्ति हि हिरण्मयं। हिरण्यबाहव इति सर्वाङ्गस्योपलक्षणम्। अन्यथा तत्पतित्वं तो न भवेदिति यत्नतः। स एषोऽन्तरिति शम्भुश्छान्दोग्ये श्रूयते शिवः। हिरण्यश्मश्रुवास्तद्वद् हिरण्यमयकेशवान्। खमारभ्य केशान्तं सर्वत्रापि हिरण्मयः।
अहमस्मि परं ब्रह्म परापर परात् परम् इति वाक्यस्य तात्पर्य वदामि श्रूयतामिदम्। अहं पदस्यार्थभूतासक्त्यात्मा शिव ईरितः स एवास्मीति वाक्यार्थ योजना भवति ध्रुवम्। सर्वोत्कृष्टश्च सर्वात्मा परब्रह्म स ईरितः परश्चात्था परश्चेति परात् परमिति त्रिधा। रुद्रो ब्रह्मा च विष्णुश्च प्रोक्ता श्रुत्यैव नान्यथा तेभ्यश्च परमो देवा परशब्देन बोधितः। वेदशास्त्रगुरूणां च वाक्याभ्यासवसाक्षिषु पूर्णानन्दमया शम्भो प्रादुर्भूतो भवेत् रिधि। सर्वभूतास्थिता शम्भो स एवाहं न संशयः तत्त्वजातस्य सर्वस्य प्राणोऽस्म्यहं शिवः इत्युक्ता पुनरप्याह शिवस्तत्त्वत्रयस्य च प्राणोऽस्मीत्यत्र पृथिव्यादिगुणान्तग्रहणान्मुने आत्मतत्त्वानि सर्वाणि गृहीतानीति भावय। पुनश्च सर्वग्रहणं विद्यातत्त्वे शिवात्मनो तत्त्वयोश्चास्म्यहं प्राणः सर्वा सर्वात्मको ह्यहं जीवस्य चान्तर्यामित्वात् जीवोऽहं तस्य सर्वदा यद्भूतं यच्च भाव्यं यद् भविष्यत् सर्वमेव च मन्मयत्वादहं सर्वा सर्वो वै रुद्र इत्यपि श्रुतिराह मुने सा हि साक्षात् शिवमुखोद्गता सर्वात्मा परमैरेभिर्गुणैर्नित्यसमन्वयात् स्वस्मात् परात्म विरहात् द्वितीयोऽहमेव हि सर्वं खल्मिदं ब्रह्मेति वाक्यार्थात् पूर्वमीरितः पूर्णोऽहं भावरूपत्वान् नित्यमुक्तोऽहमेव हि पशवो मत्प्रसादेन मुक्ता मद्भावमाश्रिता योऽसौ सर्वात्मका शम्भोऽसोऽहं मनसा शिवोऽस्म्यहम् इति वै सर्ववाक्यार्थो वामदेव शिवोदितः इति स श्रुतिवाक्याभ्याम् उपदिष्टार्थमादरात् साक्षात् शिवैक्यदं पुंसां शिशोर्गुरुरुपाधिशेत् आदाय शङ्खं साधारमस्त्रमन्त्रेण भस्मना सोऽद्य तत्पुरता स्थाप्य चतुरस्रे समर्चिते ओमित्यभ्यर्च गन्धाद्यैरस्त्रं वस्त्रोपशोभितं वसितं जलमापूर्य सम्पूज्योमिति मन्त्रतः सप्तधैवाभिमन्त्र्यात् प्रणवेन पुनश्च तं यस्त्वन्तरं किञ्चिदपि कुरुते सूतिभीतिभाक् इत्याह श्रुतिसत्तत्त्वं दृढात्मा गतभिर्भव इत्याभास्य स्वयं शिष्यं देवं ध्यायन् समर्चयत् शिष्यासनं सम्प्रपूज्य सदुत्थापनमार्गतः शिवासनं च संकल्प्य शिवमूर्तिं प्रकल्पयेत् पञ्चब्रह्माणि विन्यस्य शिरापादावसानकं मण्डवक्त्रकलाभेदै प्रणवस्य कला अपि अष्टत्रिंशन्मन्त्ररूप शिष्यदेहितमस्तके समावाह्य शिवं मुद्रा स्थापनीया प्रदर्शयेत् ततश्चाङ्गानि विन्यस्य सर्वज्ञानीत्यनुक्रमात् कल्पयेदुपचाराश्च षोडशासनपूर्वकान् पायसान्नञ्च नैवेद्यं समर्प्योमग्निजायया गण्डूसाचमनाध्यादिधूपदीपादिकं क्रमात् नामाष्टकेन सम्पूज्य ब्राह्मणैर्वेदपारगै जपेद्ब्रह्म विदाप्नोति भृगुर्वैवारिणस्ततः यो देवानामुपक्रम्य यः परासमहेश्वरः इत्येतं तस्य पुरता कल्भारादिविनिर्मिताम् आदाय मालामुत्थाय श्रीविरूपाक्षनिर्मिते शास्त्रे पञ्चाशिके रूपे सिद्धस्कन्धं जपेक्षणै ख्याते पूर्णोऽहमित्येतं सानुकूलेन चेतसा देशिकस्तस्य शिष्यस्य कण्ठदेशे समर्पयेत् तिलकं चन्दनेनाथ सर्वाङ्गालेपनं पुनः स्वसम्प्रदायानुगुणं कारयेच्च यथाविधि ततश्च देशिका प्रीत्या नाम श्रीपादसङ्गीतं छत्रं च पादुकां दद्या दुर्वाकल्पविकल्पनं
व्याख्यातृत्वञ्च कर्मादि गुरुवाचनपरिग्रहम् अनुगृह्य गुरुस्तस्मै शिष्याय शिवरूपिणे शिवोऽहमस्मीति सदा समाधिस्थो भवेति तं सम्प्रोक्ष्यात् स्वयं तस्मै नमस्कारं समाचरेत् सम्प्रदायानुगुण्येन नमस्कुर्युस्तथा परे शिष्यस्तदा समुत्थाय नमस्कुर्यात् गुरुं तथा गुरोरपि गुरुं तस्य शिष्याश्च स्वगुरोरपि एवं कृतनमस्कारं शिष्यं दद्यात् गुरु स्वयं सुशीलं यत वाचं तं विनयावनतं स्थितम् अद्य प्रभृति लोकानामनुग्रहपरो भव परीक्ष वत्सरं शिष्यमङ्गीकुरु विधानतः रागादिदोषान् संत्यज्य शिवध्यानपरो भव सत्सम्प्रदाय संसिद्ध्यै सङ्गं कुरु न चेतरै अनभ्यर्च्य शिवं जातो मा भुङ्क्त्वा प्राणसंक्षयं गुरुभक्ते समास्थाय सुखी भव इति क्रमात् गुरुवरो दयालुर्ज्ञानसागरः सानुकूलेन चित्तेन समं शिष्यं समाचरेत् तव स्नेहान्मया यं वै वामदेव मुनीश्वर योगपट्टप्रकारस्ते प्रोक्तो गुह्यतरोऽपि इत्युक्त्वा सन्मुखस्तस्मै क्षौरस्नानविधिक्रमं वक्तुमारभते प्रीत्यायतीनां कृपया शुभम् इति श्रीशिवमहापुराणे षष्ठ्यां कैलाससंहितां योगपट्टविधिवर्णनं नामैकोनविंशोऽध्यायः। ओम नमः शिवाय। वीडियो को लाइक शेयर सब्सक्राइब करें। अपने घर में नित्य प्रति सुबह शाम वीडियो को चलाएं और जिससे घर की नकारात्मक ऊर्जा सब समाप्त होकर सकारात्मक ऊर्जा उत्पन्न होगी। भूत प्रेत पिशाच दरिद्रता सब नष्ट हो जाएगी। ओम नमः शिवाय।